नमो नमः सर्वेभ्यः। मम नाम दक्षा भगिनी अस्ति। अत्र भवतां सर्वजनानाम् अहं स्वागतं करोमि। श्रूयत् वयं सर्वे सुचारु जानामि अस्माकं भारतदेशः अतीव प्राचीन एवं धर्मप्रियदेशः अस्ति। अस्माकं भारतदेशे जनानाः अपि लोकप्रिय एवं धर्मप्रियः अस्ति। अस्माकं भारतदेशस्य संस्कृतिः अपि प्राचीना अति बहु प्राचीनः अस्ति। अस्माकं भारतदेशे पञ्चाङ्गे 12 मासः अस्ति। एतानि 12 मासे श्रावणमासः इति अतीव पवित्रमासः अस्ति। श्रावणमासः भगवान् शिवस्य अतीव प्रिय एवं रोचते। शिवस्य श्रावणमासे जनाः शिवस्य पूजा अर्चनाम् अपि करिष्यति। तर्हि अस्माकं पञ्चाङ्गे 12 मासे श्रावणमासः अतीव श्रेष्ठः पवित्रम् अपि अस्ति। अद्य श्रावणमासस्य अन्तिमदिनः अस्ति। तर्हि अहं 12 ज्योतिर्लिङ्गानि श्लोकः भगवान् शिवस्य चरणे अर्पणामि। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओमकारममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्कर सेतुबन्धेतु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं दुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नर सप्तजन्मकृतं पापं स्मरणेन विनश्यति। नमो नमः। अस्तु। जयतु संस्कृतं, जयतु भारतम्।